बगलामुखी कवचम्। श्रीगणेशाय नमः। श्रीदेव्योवाच राज्ञाम् मण्डलिका देवी बगलोपरि सर्पदाम् सवर्णानाम् महादेव धनविप्लुतचेतसाम् दुष्टसर्पादिजन्तूनाम् स्तम्भनम् वद शङ्कर। श्रीभैरव उवाच पुरा कृतयुगे देवी बाधक्षोभ उपस्थिते महार्णवानामेकत्वे गते क्षोभम् भयम् ययुः सेन्द्राः स वैष्णवाः सर्वे सभयम् मामुपस्थिताः शिव शङ्कर रुद्रेश रक्षास्मान् शरणागतान् महाबातादिसंक्षोभ भयादस्मान् महार्णवात् तच्छ्रुत्वाहम् महेशानि कवचम् पूर्वनिर्मितम् दत्तवान् सर्वदेवेभ्यो महाभयनिकृन्दनम् कवचम् बगलामुख्याः शिवप्राणप्रदम् महत्।